नारायणीयं दशकं 20 प्रियव्रतस्य प्रियपुत्रभूतात् अग्नीन्द्रराजादुदितो हिनाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्य कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञा स्वतुल्यं सुतमर्त्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते नाभिः प्रियाय मथमेरुदेव्यां त्वमंसतो भूरुषभाभिधानः अलोकसामान्यगुणप्रभाव प्रभाविता शेषजनप्रमोदः त्वयि त्रिलोकी वृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदन्ते इन्द्रस्त्वदुत्कर्ष कृतादमार्षात् ववर्षनास्मिन्न च नाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेनद्व्यवददाः सुवर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अतोद्वहन्नात्मरताशयोऽपि अजीजनस्त्रत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा न वा भवन् योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वसीतिस्तव शेषपुत्राः तपोबलाद्भूसुरभूयभीयुः उक्त्वा शुभेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गं स्वयं गतः पारमहंस्यवृत्तिम् अधा जडोन्मत्तपिशाचचर्यां परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नां महीनात्मरसाभिलीनः शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्यपरं स्वरूपं दवाहृताङ्गः कुटकाचले त्वं तापान् ममापाकुरुवातनाथ नारायण अखिलगुरो भगवन्नमस्ते सर्वं श्रीकृष्णार्पणमस्तु।